नमस्काराः। अद्य वैयाकरणभूषणसारस्य धात्वर्थप्रकरणे 20 पाठः। मार्च् मासस्य 28 दिनाङ्कः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। भूषणसारस्य धात्वर्थप्रकरणे भावनायाः धात्वर्थत्वसाधनम् अधीयमानमस्ति। भावना आख्यातार्थः नाम तिङर्थः न तु धात्वर्थः इति मीमांसकाः अवतिष्ठन्ते। तत्खण्डनपुरस्सरं धात्वर्थः एव भावना इति स्थापयितुं कौण्डभट्टः प्रयतते। तत्र सूत्रप्रामाण्यं प्रदर्शयति। पाणिनिना भुवादयो धातवः इति धातुसंज्ञावाचकं सूत्रं प्रणीतं। तस्य सूत्रस्य अर्थः क्रियावाचकत्वे सति भादिगणपठितत्वं धातुत्वम् इति भवति। कथम् एतादृशः अर्थः अस्मात् सूत्रात् निष्पद्यते इति चेत् एकं क्षणम्। भुवादयो धातवः इत्यत्र भू वा इति धातुद्वयमस्ति। भूश्च वाश्च भुवौ। भुवौ आदि येषां ते। आदि इत्यत्र आदिश्च आदिश्च आदि इति एकशेषः क्रियते द्वयोः आदिशब्दयोः। तत्र एकः आदिशब्दः व्यवस्थावाचकः अपरश्च प्रकारवाचकः इति। व्यवस्थावाचकः इत्युक्ते भू एध स्पर्ध इत्येवं क्रमेण ये पठ्यन्ते, अर्थात् गणपाठे भू सत्तायाम् इत्यादि धातुपाठे ये यानि शब्दस्वरूपाणि पठ्यन्ते। पुनश्च प्रकारवाचकः अपरः आदिशब्दः। वा आदिः इत्यत्र वा प्रकारकाः अर्थात् वा सदृशाः इत्यर्थः। सादृश्यञ्च अत्र क्रियावाचकत्वेन इति स्वीक्रियते। एवञ्च क्रियावाचकत्वं भादिगणपठितत्वम् इति उभयं यस्य अस्ति स एव धातुः भवति इति सूत्रार्थः भवति। किमर्थम् उभयमपेक्षितं? क्रियावाचकत्वं धातुत्वम् इति वा उच्यतां, भादिगणपठितत्वं वा धातुत्वम् इति उच्यताम् इति चेत् न शक्यते। यतोहि यदि क्रियावाचित्वमात्रं धातुत्वं क्रियावाचकत्वं धातुत्वम् इत्युच्यते तर्हि कानिचन अव्ययान्यपि क्रियावाचकानि सन्ति। यथा हिरुक् नाना इत्यादीनि वर्जनरूपक्रियां बोधयन्ति। एवञ्च तयोरपि तेषामपि तादृशानाम् अव्ययानामपि धातुसंज्ञा प्रसज्येत। अस्तु, तर्हि भादिगणपठितत्वं धातुत्वम् इत्येव अङ्गीकुर्मः इति चेत् यावादीनां धातुसंज्ञाप्रसङ्गः इति प्रतिपादितं। या इति सर्वनाम। यद् शब्दस्य स्त्रीलिङ्गे या इति भवति। धातुपाठे तु या प्रापणे इति या रूपः धातुरपि पठ्यते। समानरूपत्वात् अस्य अपि या इत्यस्य धातुत्वं स्यात्। एवमेव वा इति विकल्पार्थे अव्ययमस्ति। वा गतिगन्धनयोः इति धातुपाठे धातुरपि पठ्यते। विकल्पार्थस्य वा इत्यस्यापि धातुत्वं स्यात्। अतः सर्वनामाव्ययादीनां यावादीनां प्रसङ्गतः न हि तत्पाठमात्रेण युक्तमित्याकरे स्फुटम् इति कारिकया केवलं धातु गणपठितत्वम् आश्रित्य धातुसंज्ञा अपि न शक्यते। केवलक्रियावाचकत्वस्यापि धातुत्वं न शक्यते। उभयमपेक्षितम् इति प्रतिपादितम्। तन्मध्ये मीमांसकैः कश्चन पूर्वपक्षः उद्भावितः। तत्र क्रियावाचकत्वम् इति भवतु, किन्तु क्रिया इत्यस्य व्यापारः इत्यर्थः न, अपि तु धात्वर्थः।
क्रिया च धात्वर्थः, धात्वर्थश्च फलमेव। अतः तथा स्वीकृते फलमात्रवाचकत्वं धातुत्वम् इति भवति, व्यापारवाचकत्वं नापेक्षितम् इति चेत् तत्र धातुत्वक्रियात्वयोः अन्योन्याश्रयदोषः प्रदर्शितः। यदि धात्वर्थत्वं क्रियात्वं धातुत्वं च क्रियावाचकत्वे सति भादिगणपठितत्वं, तर्हि धातुत्वं किम् इत्यवगमनार्थं क्रियात्वं क्रियात्वावच्छिन्नत्वे सति भादिगणपठितत्वम् इत्युच्यते। अतः धात्वर्थस्य ज्ञानार्थं क्रियात्वज्ञानमपेक्ष्यते, क्रियात्वस्य ज्ञानार्थं धातुत्वं धातुः नाम कः इत्यस्य धात्वर्थत्वस्य ज्ञानमपेक्ष्यते इत्यतः परस्पराश्रयः भवति, स च दोषः। धातुत्वं धात्वर्थत्वं क्रियात्वं चेत् धातुत्वं च क्रियार्थता अन्योन्यसंशयः स्पष्टः। तस्मादस्तु यथाकरम्, आकरं नाम भाष्यं, यथा भाष्यं क्रिया क्रिया नाम व्यापारः, तद्वाचकत्वे सति भादिगणपठितत्वं धातुत्वम् इत्येव भवतु। एवञ्च भावना धात्वर्थ एव इति सूत्रादेव कण्ठरवेण सूत्रकारेणैव उद्घुष्यते इत्यर्थः। तदन्यतमत्वं धातुत्वम् इति स्वीकर्तुमपि न शक्यते। तत्र क्रियात्वं नाम धात्वर्थत्वम् इत्युच्यते। तत्र धातुः नाम कः इति चेत् क्रियावाचकः भादिगणपठितः धातुः इति न, शृङ्गग्राहितया ये धातुः इति इष्यन्ते ते सर्वे धातवः तदन्यतमत्वं धातुत्वम् इति यदि उच्यते तर्हि भुवादयो धातवः इति सूत्रं वा किमर्थम्? यदि एवं शृङ्गग्राहितया परिगणनमात्रेणैव धातुः कः इति वक्तुं शक्यते तर्हि भुवादयो धातवः इति सूत्रस्य किं वा प्रयोजनम्? अतः सूत्रं व्यर्थमेव स्यात्, तादृशं परिगणनं न शक्यते। अस्तु, धातूनां परिगणनं मास्तु, तर्हि फलांशानां परिगणनं कुर्मः। ये धातूनां फलानि सन्ति तेषां परिगणनं कृत्वा तदन्यतम वाचकत्वं धातुत्वं नाम क्रियात्वं नाम धात्वर्थत्वं, धात्वर्थाः के इति चेत् परिगणनं कुर्मः। यानि यानि फलानि सन्ति तानि सर्वाणि परिगणय्य तदन्यतमवाचकत्वं धातुत्वम् इति उच्यते चेत् अन्योन्याश्रयदोषः निवारयितुं शक्यते इत्यभिप्रायः। किन्तु तथा सति विकल्पयति इति प्रयोगः अस्ति। धातुः तत्र फलं भवति विकल्पः, अतः फलांशानां परिगणने विकल्पस्यापि अन्तर्भावः भवति। यदि विकल्पः अपि फलं तर्हि तद्वाचकस्य वा इति अव्ययस्यापि धातुत्वस्य प्रसङ्गः भवति इति पूर्वोक्तः दोषः अत्रापि उद्भाव्यते। एवञ्च भावना धात्वर्थ एव इति अङ्गीकर्तव्यम् इति बहुभिः युक्तिभिः कौण्डभट्टेन प्रतिपादितम्। एनी क्वेश्चन्स्? कश्चित् सन्देहः? नास्ति, अग्रे सरामः। तर्हि ननु अस्यैव धातुत्वे अस्ति इत्यादौ क्रिया प्रतीत्यभावात् अस्त्यादीनां तदवाचकानाम् अधातुत्वप्रसङ्गः इत्यत आह। अस्यैव धातुत्वे, अस्यैव नाम क्रियावाचित्वे सति भादिगणपठितः धातुः इत्युक्तम्। एष एव धातुः नाम यो यो धातुः स सर्वोऽपि भादिगणपठितः क्रियावाचकश्च इति यदि अङ्गीक्रियते तर्हि अस्ति इति प्रयोगः अस्ति। अस धातुः, अस भुवि, भू नाम भूसत्तायां, सो इट् मीन्स् जस्ट् टु एक्सिस्ट्। तत्र अस्ति इत्यादौ क्रिया प्रतीत्यभावात्, क्रिया का तत्र? What is the kriya there? So if you just say asti, kriya nasti kila. Asti is to just be, okay, not to do something. Evancha satta rupam phalameva tatra pratiyate, natu kachit kriya. Kriya pratityabhavat astyadinam tad avachakanam, tat nama kriya avachakanam adhatutva prasangaha. Yadi kriya nochyate, vyaparaha nochyate, tarhi sah dhatuh na syat. अतः क्रियावाचित्वे सति भादिगणपठितः धातुः इति
न अङ्गीकर्तुं शक्यते इति पूर्वपक्षः। यतोहि अस्ति भवति विद्यते इत्यादिषु धातुषु सत्तारूपस्य फलस्यैव प्रतीतिः न तु कस्यचित् व्यापारस्य प्रतीतिः नास्ति इत्यतः एतेषां धातुत्वं न स्यात् इति आपत्तिः प्रदर्श्यते। ननु अस्यैव धातुत्वे अस्ति इत्यादौ क्रियाप्रतीत्यभावात् अस्त्यादीनां तदवाचकानाम् अधातुत्वप्रसङ्गः इत्यत आह। द्वादशकारिकायाः इदम् अवतरणम्। अतः एतावदेकादशकारिकायां किमुक्तं तस्मादस्तु यथाकरम् इत्युक्त्वा यथाकरं नाम भादिगणपठितत्वं क्रियावाचकत्वे सति भादिगणपठितत्वं धातुत्वम् इति सिद्धान्तितं। यदि अयमेव धातुः तर्हि अस् इत्यादीनां धातुत्वमेव न स्यात् इत्यापत्तिः इत्यत आह। यं द्वादशकारिका। अस्त्यादावपि धर्म्यंशे भाव्ये स्त्येव हि भावना अन्यत्राशेषभावात्तु सा तथा न प्रकाशते। अस्त्यादौ अपि धर्म्यंशे भाव्ये अस्त्येव हि भावना अन्यत्र अशेषभावात्तु सा तथा न प्रकाशते। अस्त्यादावपि धर्म्यंशे भाव्ये भावना अस्त्येव अन्यत्र अशेषभावात् सा तथा न प्रकाशते इत्यन्वयः। कोऽर्थः कौण्डभट्टेन इव विव्रियते। अस्त्यादौ नाम असभुवि इत्यादौ इत्यादिषु धातुषु सत्तार्थकेषु धातुषु इत्यर्थः। धर्म्यंशे नाम धर्मिभागे। धर्मः नाम अत्र फलं। फलम् अस्य अस्ति इति धर्मी नाम कर्ता। कथं कर्ता? फलं कुत्र भवति? फलाश्रयः किम्? सामान्यतः फलाश्रयः किम्? कर्म। सत्यं, फलाश्रयः कर्म। सो नार्मल थिंग फलाश्रय इज कर्म। व्यापाराश्रयः कर्ता इत्येव। किन्तु अत्र फलम् अस्य अस्ति इति धर्मी कर्ता। किमर्थम्? अकर्मकधातुस्थले कर्ता एव फलाश्रयः। सकर्मकधातुस्थले कर्म फलाश्रयः। अकर्मकधातुस्थले कर्ता एव कर्म। तत्रैव व्यापारः फलम् उभयमपि तत्रैव अस्ति। अतः अत्र धर्मी नाम कर्ता इत्यस्तः। धर्मिणि भागः। भागः नाम प्रकारतया विशेषणतया भासमानः अर्थः फलम्। धर्म्यंशे नाम धर्मिभागे फले इत्यर्थः। धर्मी कर्ता, कर्तुः भागः नाम प्रकारतया भासमानः अर्थः फलम्। फले भाव्ये। भाव्ये नाम भाव्यत्वेन विवक्षिते। भाव्यत्वं नाम साध्यत्वं। पूर्वमपि दृष्टमस्माभिः। व्यापारस्तु भावनाभिधा साध्यत्वेन अभिधीयमाना क्रिया इति। अतः फले साध्यत्वेन विवक्षिते। भावना अस्त्येव। भावना नाम व्यापारः भवत्येव। फलं द्विविधं भवति। सिद्धं। So when it is given as a ready-made thing, then we call it as a siddha. But what is sadhya? That which has to be generated through a process. Tadeva sadhyam. Yatra satta, even the phala which is satta api sadhyatvena vivakshyate. See, sadhyatvam vivakshadhinam natu padarthadhinam. Yatha sutram ityasti. Sutram iti द्रव्यं सिद्धः पदार्थः। किन्तु सूत्रयति इति प्रयोगः। नाम कः? सूत्रं निष्पादयति, सूत्रस्य रचनां करोति इति। सूत्रम् इति उच्यते चेत् द्रव्यं सिद्धः पदार्थः। यदा तु सूत्रयति इति क्रियारूपेण उच्यते तदा सूत्रस्य साध्यत्वं। साध्यत्वं means it has to be generated through a process. You are referring to a process through which you generate the phala. तः सर्वस्यापि द्रव्यस्य साध्यत्वेन विवक्षा संभवति. So anything can be expressed as being sadhya. Okay? यथा घटयति नाम घटं
करोति अथवा घट इव आचरति इत्यादिषु अर्थेषु पुत्रीयति पुत्रम् आत्मनः इच्छति इत्यर्थे पुत्र इति सिद्धस्य द्रव्यस्यापि पुत्रीयति इति साध्यत्वेन प्रतीतिः भवति। एवं यत्र सत्तारूपं फलं साध्यत्वेन विवक्ष्यते। So when existence is being expressed as to be achieved, it is not a taken for, it is to be achieved. इति साध्यत्वेन विवक्षा यत्र भवति तत्र भावना अस्त्येव। अस्त्यादावपि धर्म्यंशे भाव्ये, धर्म्यंशे नाम फले भाव्यत्वेन साध्यत्वेन विवक्षिते अस्त्येव भावना अस्त्येव नाम व्यापारः विद्यत एव। अयमर्थः स ततो गतो न वा इति प्रश्ने सः कश्चित् ततः गतो न वा गतवान् वा न वा इति प्रश्ने महता यत्नेन अस्ति इति प्रयोगे तदा उत्तरं किं? स ततो गतो न वा इति प्रश्ने has he gone or not इति प्रश्ने he is there अस्ति इति उत्तरं। क्रियाविषयकः प्रश्नः गतः वा न वा, तत्र अस्ति इति प्रयोगः क्रियते। तत्र किं भवति? सत्तारूपफलानुकूला भावना प्रतीयत एव। अतः as opposed to the गमनक्रिया अस्ति इत्युक्ते अत्रैव तस्य सत्ताम् अनुकूलयितुं काचित् भावना व्यापारः अपेक्षितः, स तु तत्र प्रतीयत एव। अयमर्थः स ततो गतो न वा इति प्रश्ने महता यत्नेन अस्ति इति प्रयोगे सत्तारूपफलानुकूला भावना प्रतीयत एव। एतत्तु अनुभवसिद्धम्। अन्यत्रापि कदाचित् सः कथमस्ति इति पृष्टे कदाचित् अस्ति इति वदामः, अथवा किं करोति इत्युक्ते अस्ति इति विशेषसन्दर्भेषु प्रयोगः भवति। तत्र अन्या काचित् ध्वनिः भवति, अयमेव दर्शयति। अग्रे पुनः आगच्छति, तत्र पश्यामः। एवम् अस्त्यादावपि धर्म्यंशे भाव्ये भावना अस्त्येव इत्युच्यते। प्रश्नः अस्ति वा नंदकुमार महोदय? प्रश्नः अस्ति वा? You have to unmute yourself if you have a question. Got answered automatically. उत्पत्त्यादिबोधने तु सुतराम् अस्ति भवति इत्यादीनाम् उत्पत्त्यर्थकत्वमपि अस्ति, सत्तार्थकत्वमपि अस्ति, उत्पत्त्यर्थकत्वमपि अस्ति। रोहितो लोहितादासीत् धुन्धुस्तस्य सुतोऽभवत् इत्यादि दर्शनात्। वाल्मीकिरामायणे अयं प्रयोगः। सीतायाः विवाहसमये राजवंशानां वर्णनं, सूर्यवंशस्य तथा चन्द्रवंशस्य उभयोः वर्णनं क्रियते। तत्र काचित् पंक्तिः रोहितः लोहितात् आसीत्। आसीत् नाम कः अर्थः? उत्पन्नः, लोहितस्य पुत्रः रोहितः इत्यर्थः। लोहितात् जातः इत्यर्थे रोहितो लोहितात् आसीत् इति असधातोः प्रयोगः। धुन्धुस्तस्य सुतोऽभवत्, तस्य सुतः धुन्धुः अभवत्। उभयत्र असधातोः भूधातोश्च उत्पत्तिः अर्थः। So he was born as his son इत्यर्थे। उत्पत्त्याद्यर्थे तु स्पष्टमेव व्यापारः दृश्यते, केवल सत्तार्थकत्वे अपि व्यापारः अस्त्येव इति प्रतिपाद्यते। किञ्च अत्र भावना विरहे यदि व्यापारः नास्ति अस्ति इत्यत्र लडादिव्यवस्था न स्यात्, तर्हि अस्ति आसीत् भविष्यति इत्यादीनां प्रयोगः कथम्? अत्र भावना विरहे लडादिव्यवस्था न स्यात्, तस्या एव वर्तमानत्वादि विवक्षायां तद्विधानात्। तस्याः नाम भावनायाः, भावनायाः वर्तमानत्वे लट्लकारः, भावनायाः भूतत्वे लुङादि लकाराः, भावनायाः भविष्यत्वे दृढादि लकाराः इति व्यवस्था। नान्तरेण क्रियां भूतभविष्यद्वर्तमानकालाः युज्यन्ते। क्रियाम् अन्तरेण नाम क्रियां विना भूतकालः भविष्यत्कालः वर्तमानकालः इत्यादि न युज्यते। अस्त्यादिभिरपि भूतभविष्यद्वर्तमानकाला व्यज्यन्ते इति भाष्यम्।
भाष्यकारः स्पष्टं वदति यदा अस्ति इत्युच्यते अथवा आसीत् भविष्यति इति तत्रापि कालस्य प्रतीतिस्तु अस्त्येव तर्हि काचित् भावना स्यात् क्रियाभेदाय कालस्तु संख्या सर्वस्य भेदिका इति वाक्यपदीयादिति वाक्यपदीये भर्तृहरिरपि वदति क्रियाभेदाय कालस्तु संख्या सर्वस्य भेदिका इति व्यापारे एव कालस्य अन्वयः पूर्वमपि अस्माभिः दृष्टं तिङर्थस्तु विशेषणम् इत्यत्र संख्यान्वयः कर्तरि व्यापारस्य क्षम्यतां कालस्य अन्वयस्तु व्यापारे एव यदि कर्तरि अथवा फले कालस्य अन्वयः तर्हि के दोषाः इति तत्रैव प्रतिपादितम् अतः तस्या एव भावनायामेव कालस्य अन्वयः तस्याः वर्तमानत्वादिविवक्षायामेव लडादिलकाराः विधीयन्ते अतः यदि अस्त्यादिभिः भावना न प्रतीयते तर्हि लडादिलकारोत्पत्तिः न स्यात् अत एव वाक्यपदीये अस्ति इयं कारिका 392 इत्यत्र दिष्टिप्रस्थसुवर्णादि मूर्तिभेदाय कल्पते क्रियाभेदाय कालस्तु संख्या सर्वस्य भेदिका सो सः वदति कथं मेजर्मेंट कथं क्रियते भेदः नाम अयं दीर्घः अयं ह्रस्वः अयं भारः गुरुः अयं लघुः इत्यादि भेदः कथं भवति दिष्टिप्रस्थसुवर्णादि दिष्टि इज अ मेजर ऑफ लेंथ यथा अस्माभिः मीटर किलोमीटर इत्यादि उच्यते तथा दिष्टिः प्रस्थः सुवर्णम् इत्यादि भारमापकाः सो दे आर मेजरमेंट्स ऑफ वेट एतत् सर्वं मूर्तिभेदाय कल्पते मूर्तीनां नाम द्रव्यानां भेदाय सो दे हेल्प इन परिच्छेद मेजरिंग द्रव्यास् क्रियाभेदाय कालस्तु whereas क्रिया or action is measured by time कालः क्रियायाः भेदकः दिष्ट्यादि मूर्तेः नाम द्रव्यस्य भेदकाः संख्या सर्वस्य भेदिका संख्या तु क्रियायामपि भवति द्रव्ये अपि भवति इति वाक्यपदीयम् तत्र अस्ति क्रियाभेदाय कालस्तु स्पष्टमुच्यते क्रिया कालः किं परिच्छिनत्ति क्रियामेव परिच्छिनत्ति so kala always measures or it helps to differentiate between action atah bhavana virahe ladadi vyavastha na syat nanmevam asti ityatra spashtam kuto na budhyate astu vadbhihi mahata tarkena uchyate tatra bhavana asti iti kintu na budhyate you do not feel the vyapara when we are talking asti अस्ति इत्युक्ते व्यापारस्य भानं न भवति किल किमर्थं नन्वेवम् अस्ति इत्यत्र स्पष्टं कुतो न बुध्यते इत्यतः अन्यत्रेति अन्यत्राशेषभावात् तु सा तथा न प्रकाशते अन्यत्र अशेषभावात् अन्यत्र नाम व्यापारे सामानाधिकरण्यात् भावनायाः फल समानाधिकरणत्वात् अन्यत्र नाम फले अशेषभावात् नाम समानाधिकरण्यात् तत्र भावना फलम् इत्युभयमपि समाने अधिकरणे विद्यते तथा च भावनायाः फल समानाधिकरण्यं तत् स्पष्टत्वे दोषः यत्र तु पृथक् पृथक् दृश्यते यथा पचति इत्यत्र व्यापारः पाचके दृश्यते विक्लित्तिरूपं फलं तु तण्डुले दृश्यते तत्र स्पष्टः व्यापारः किन्तु यत्र उभयं समनियतं यत्र फलमपि तत्रैव अस्ति व्यापारोऽपि तत्रैव अस्ति तत्र फलमेव स्फुटतरं भासते भावनायाः तथा भानं न भवति तत्र सामान्याधिकरण्यमेव कारणम् इति नन्वेवं किं करोति इति प्रश्ने पचति इत्युत्तरस्य इव अस्ति इत्युत्तरमपि स्यात् इति चेत् इष्टापत्तेः तदा वदन्ति यदि अस्ति इत्यत्रापि भावना प्रतीयते तर्हि कोऽपि किं करोति इति पृच्छति तदा केवलम् अस्ति इति उत्तरमपि भवितुमर्हति किं करोति इत्युक्ते किं वक्तव्यं पठति लिखति पचति इत्यादि क्रियाविशेषाः एव अस्माभिः उच्यन्ते अस्ति सर्वे तु सन्ति एव तर्हि सर्वेषामपि अस्ति इति उत्तरं भवति किल इति चेत् इष्टापत्तिः
भवितुमर्हति किं करोति इति पृष्टे यदि क्रियाविशेषस्य विवक्षा नास्ति तर्हि अस्ति इत्येव उत्तरमपि भवितुमर्हति यथा कश्चित् निरुद्योगी उद्योगं किमपि न करोति गृहे कालयापनं करोति तस्य मातरं यदि पृच्छामः किं करोति पुत्रः सः किं वदति अस्ति इत्युक्ते अन्यत् विशिष्टं कार्यं किमपि न करोति इति ध्वनयितुम् अस्ति इति प्रयोगं तु सा करोत्येव अतः इष्टापत्तिः तादृशम् उत्तरं भवितुम् अर्हति अन्यदुदाहरणम् अत्र दीयते आसन्नविनाशं कञ्चित् उद्दिश्य कश्चित् मृतप्रायः almost dead तम उद्दिश्य अथवा तस्य विषये किं करोति इति प्रश्ने अन्य कश्चित् पृच्छति किं करोति एषः इति पचति इत्युत्तरस्य इव अस्ति इत्युत्तरस्य सर्वसम्मतत्वात् किं करोति इत्युक्ते अस्ति इतोपि प्राणाः न गताः प्राणान् धरति नाम सत्ता सत्तानुकूलः व्यापारः विद्यते इति अस्ति इत्युत्तरस्य सर्वसम्मतत्वात् तस्मिन् काले आसन्नविनाशस्य विषये किं करोति इति प्रश्नस्य अस्ति इति उत्तरं सर्वसम्मतम् इतरत्र तु किन्तु प्रायेण यदा व्यवहारः क्रियते सुस्थतया निश्चिते कश्चित् स्वस्थः अस्ति सम्यक् अस्ति इति यदा ज्ञायते तदा किं करोति इति प्रश्नः पाकादि विशेषगोचरः तदा कृ धातुना क्रिया विशेषस्य विवक्षा एव भाति न तु केवलस्याः सत्तायाः यथा हि सत्ता ज्ञाता so it is assumed I mean it is very obvious that he is fine he exists यदा सः अस्ति इति स्पष्टमस्ति तदैव किं करोति इति प्रश्नस्य उद्भवः अतः यत्र सत्ता न संदिग्धा तत्र अस्ति इति उत्तरं न भवति प्रायेण so as a general dialogue if somebody asks what is he doing nobody will say he is or he exists यतोहि तत्र existence इत्येतत् assumed सः सम्यक् अस्ति क्रियाविशेषः कः इत्येव प्रष्टुः आशयः अतः क्रियाविशेषस्यैव उत्तरत्वम् इति सर्वसम्मतं किन्तु प्रसङ्गविशेषे यथा आसन्नविनाशस्य यथा वा अन्यत्रापि भवति व्यवहारे दृश्यते in व्यवहार we see there are sometimes when we say अस्ति किं करोति इत्युक्ते अन्यत् किमपि विशेषं न करोति केवलम् अस्ति इति व्यवहारः दृश्यते अतः तत्रापि भावना अस्ति अस्त्यादावपि धर्म्यंशे भाव्ये अस्त्येव हि भावना अन्यत्राशेषभावात् तु सा तथा न प्रकाशते ननु एवं सो अनया इयं कारिका समाप्ता अर्थात् भावना वाच्या भावना धातुवाच्या सर्वेषां धातूनां भावना वाच्या अस्त्यादीनामपि भावना वाच्या इत्येवं साधितम् एनी क्वेश्चन्स् in what we did so far Dhan Prakash the question here is whether the particular dhatu is read in the dhatu patha as well as does it have a kriya. That is the whole purpose of this particular karika. Now the question is, he's saying, the Mimamsakara is saying that as dhatu does not have any action, so we are proving that it has action. Yes. Madam? Yes. The question is, what is their mind? What is in their mind? How do they refer to this? No, for them, dhatu is only phalamatra vachakatvam. So as long as there is phala, it is a dhatu. It does not have to be a kriya vachaka. So as long as it is in the dhatu patha, they say as is a dhatu. So what? It has the phala. Phalam tu pratiyate eva satta rupam phalam. Asmadmate phalam eva arthaha dhatoho. They don't expect vyapara in a dhatu at all. Okay. They expect vyapara only in the prachaya. Yes. The akhyata. Yeah. Thank you. Thank you. So once it is a dhatu and then you add the akhyata, then you get the vyapara or the kriti or something. So therefore them it does not have to be a kriyavachaka. Any other questions? Nanvevam.
भावनायाः फलनियतत्वात् फलाश्रयस्य च कर्मत्वात् क्रियावाचकत्वे सर्वेषां क्रियावाचकत्वे सकर्मकतापत्तिः इत्यतः आह। भावनायाः फलनियतत्वात्, since bhavana is always accompanied by phala. Vyapara means it should achieve something, which is the phala. Phalashrayasya cha karmatvat. Sarvatra phalashrayah karma iti jnatam. Sarvesham kriyavachakatve. Yadi sarve dhatavah kriyavachakaah tarhi sarvesham phalam bhavati. तस्य फलस्य आश्रयः कर्म च भवति तर्हि सर्वे धातवः सकर्मकाः सकर्मकतापत्तिः इत्यतः आह। इत्येवं त्रयोदशकारिकाम् अवतारयति। त्रयोदशकारिकायां सकर्मक अकर्मक धातूनां भेदः दर्श्यते। सर्वेषां धातूनां फलव्यापार उभयवाचकत्वे सर्वत्र फलाश्रयत्वात् कर्म संभवति। तर्हि सकर्मकम् इत्यस्य किं कर्मणा सह वर्तते, यस्य कर्म अस्ति सः सकर्मकः इति चेत् सर्वेषामपि कर्म अस्त्येव। तर्हि सर्वे धातवः सकर्मकाः इति भवति किल इति चेत् तथा सति सर्वे धातवः सकर्मकाः स्युः इति आपत्तिः। अत आह फलव्यापारयोरेकनिष्ठतायाम् अकर्मकः धातुस्तयोर्धर्मिभेदे सकर्मक उदाहृतः। सत्यं सर्वत्रापि भवत्येव फलं व्यापारः उभयं भवति, तयोराश्रयः अपि भवति। यत्र फलव्यापारयोः एकनिष्ठतायाम् एकस्मिन्नेव अधिकरणे फलं व्यापारश्च दृश्यते सः अकर्मकः धातुः। तयोः धर्मी भेदे, धर्मी नाम आश्रयः, फलाश्रयस्य व्यापाराश्रयस्य च भेदे सकर्मक उदाहृतः। So this is the standard or the siddhanta definition of sakarmaka and akarmaka. We have been telling this again and again through the karikas. Vastutah siddhanta idanim uchyate. फलव्यापारयोः एकनिष्ठतायां धातुः अकर्मकः धर्मिभेदे सकर्मकः उदाहृतः। एकनिष्ठतायां नाम एकमात्रनिष्ठतायां भिन्नाधिकरण अवृत्तितायाम् इति यावत्। when they are ekaniष्ठतायाम् इत्यत्र सावधारणम् उच्यते। एकमात्रनिष्ठतायां when they are present only in one thing or entirely in the same अधिकरण। भिन्न अधिकरण अवृत्तितायां when they are not present in भिन्नाधिकरण। किमर्थम् एवम् उच्यते? तेन गम्यादौ फलस्य कर्तृनिष्ठत्वे अपि नातिव्याप्तिः। गमधातुः अस्ति, तस्य कः अर्थः? उत्तरदेशसंयोगानुकूलः व्यापारः। फलं किम्? उत्तरदेशसंयोगः। संयोगश्च द्विष्ठः। So sanyoga is a sambandha and it is always with two things. You cannot have samyoga with just one thing. So yatra sanyogah phalam ityuchyate तत्र उत्तरदेशे चैत्रे यः गच्छति, यदि चैत्रः गच्छति इति प्रयोगः, तर्हि उत्तरदेशस्य संयोगः नाम संयोगः ग्रामे अपि अस्ति चैत्रे अपि अस्ति. So that sanyoga, so that sanyoga with a different place, so it is in that place. ग्रामे अपि संयोगः अस्ति, चैत्रे अपि संयोगः अस्ति. अतः यत् चैत्रे व्यापारः अस्ति, एकनिष्ठता अस्ति किल? चैत्रे व्यापारोऽपि अस्ति, संयोगरूपं फलमपि अस्ति, तर्हि अयं धातुः अकर्मको वा इति चेत् न। अत एव उच्यते एकमात्रनिष्ठतायां तत्र फलं चैत्रे एव नास्ति, भिन्न अधिकरण अवृत्तितायां भिन्ने अधिकरणे न भवेत्। अत्र तु भिन्ने अधिकरणे ग्रामे अपि फलमस्ति, अतः सः अकर्मकः न। फलव्यापारयोः एकमात्रनिष्ठतायां भिन्न अधिकरण अवृत्तितायाम् अकर्मकः धातुः। यत्र एकस्मिन्नेव फलं व्यापारं इत्युभयं दृश्यते, भिन्नम् अधिकरणं नास्त्येव, तादृशः धातुः अकर्मकः। अत्र यद्यपि फलं चैत्रे नाम व्यापाराश्रये अपि अस्ति, अन्य आश्रये अपि अस्ति, अन्यस्मिन् अधिकरणे अपि अस्ति, अतः अयं गमधातुः अकर्मकः न। तेन गम्यादौ फलस्य कर्तृनिष्ठत्वे अपि न अतिव्याप्तिः, नाम अकर्मकलक्षणस्य अतिव्याप्तिः न। गमधातुः सकर्मकः इत्येव सिद्धान्तः। अकर्मको यथा भ्वादिः
तर्हि के अकर्मकाः धातवः भू इत्यादयः भूसत्तायां तत्र सत्तारूपं फलं तदनुकूलः व्यापारः उभयमपि एकस्मिन्नेव भवति एकाधिकरणकम् तयोः नाम फलव्यापारयोः आश्रयभेदे धर्मिभेदे नाम आश्रयभेदे सकर्मकः यथा पचति फलाश्रयः तण्डुलः व्यापाराश्रयः चैत्रः इति फलव्यापारयोः आश्रयभेदे सकर्मकः इत्यर्थः उक्तं च वाक्यपदीये अत्र वाक्यपदीयस्य अन्यामेकां कारिकां समर्थकत्वेन वदति कौण्डभट्टः उद्धरति आत्मानमात्मना बिभ्रत् अस्तीति व्यपदिश्यते अन्तर्भावाच्च तेनासौ कर्मणा न सकर्मकः इति वाक्यपदीये तृतीयकाण्डे इयं कारिका आत्मानम् आत्मना बिभ्रत् नाम धरन् इत्यर्थः स्वस्य धारणं क्रियते टु होल्ड oneself by his own effort that is sapta आत्मानम् आत्मना बिभ्रत् अस्ति इति व्यपदिश्यते तदैव अस्ति इति व्यवहारः तत्र बाह्यस्य अन्यस्य कस्यचित् व्यापारः न स्वस्यैव व्यापारः स्वस्य धारणार्थं बिभ्रदिति तेन स्वधारणानुकूलः व्यापारः अत्रापि गम्यते इति भावः अतः भर्तृहरेरपि स एव आशयः अस्त्यादावपि भावना अस्त्येव इति अत एव आत्मानमात्मना बिभ्रत् इति प्रयोगः बिभ्रत् नाम धरन् इत्यर्थः टु होल्ड और टु बेयर oneself by one's own efforts is asti so that is when we use asti आत्मानमात्मना बिभ्रत् अस्तीति व्यपदिश्यते अन्तर्भावाच्च तेनासौ कर्मणा न सकर्मकः तेन कर्मणा अन्तर्भावात् तेन कर्मणा सकर्मकः न तेन कर्मणा सकर्मकत्वं तु न किमर्थम् अन्तर्भावात् फलांशेन समानाधिकरण्यसत्वात् सः व्यापारः भरणरूपः व्यापारः फलेन समानाधिकरणः अन्तर्भूतः सो इट् इस् मर्ज्ड वित् द फल सः व्यापारः अस्ति तत्रैव फलमपि दृश्यते अतः सकर्मकत्वं न उक्तं च वाक्यपदीये आत्मानमात्मना बिभ्रत् अस्तीति व्यपदिश्यते अन्तर्भावाच्च तेनासौ कर्मणा न सकर्मकः इति बिभ्रदिति तेन स्वधारणानुकूलः व्यापारः अत्रापि गम्यते इति भावः तेन कर्मणा सकर्मकत्वं तु न किमर्थम् अन्तर्भावात् फलांशेन तस्य व्यापारस्य समानाधिकरण्यसत्वात् इत्यर्थः So can you please repeat which one? This one. So the Vakyapadiya says asti. What is asti? Atmanam atmana bibhrat. Holding or bearing atmanam, one's self, atmana, by one's own efforts. That is called as asti. Asti iti vyapadishyate. Vyapadishyate nama vyavahriyate. So what do we mean by asti? He is performing that vyapara which is required for sustaining oneself by one's own efforts. Atmanam atmana bibhrat. So Bhartrahari is very clearly stating that asti also has the vyapara of sustaining or holding oneself. तेन स्वधारण अनुकूलः व्यापारः अत्रापि गम्यते तर्हि किमर्थं न सकर्मकः तेनासौ कर्मणा न सकर्मकः बट आत्मानं बिभ्रत् so holding oneself so he is saying atma itself is the karma किन्तु तेन कर्मणा by that self even though there is karma सः सकर्मकः न भवति किमर्थम् अन्तर्भावात् आत्मना आत्मानं so the phalashraya which is karma is merged with the karta which is atman so both are merged together antarbhavat which is what we mean by samanadhikaranya since they are both merged together the karta and karma that is the phalashraya and vyaparashraya since phala and vyapara are both merged together in the same adhikarana we don't call it as sakarmaka so what he says फलव्यापारयोर एकनिष्ठतायां सकर्मकः धातुस्तयोर धर्मिभेदे क्षम्यतां फलव्यापारयोर एकनिष्ठतायाम् अकर्मकः धातुस्तयोर धर्मिभेदे सकर्मक उदाहृतः इत्यस्यैव
So this karika of Vakyapadiya is expressing the same thing. Okay, very similar. अस्तु तर्हि एतादृशाः प्रयोगाः सन्ति. आत्मानं जानाति, knows oneself. इच्छति, आत्मानम् इच्छति. अत्र व्यापारः फलं सर्वं समानमस्ति किल इत्युक्ते समानाधिकरण्यम् अस्ति, एकनिष्ठता अस्ति. कथं सकर्मकत्वम् इति प्रश्नः. आत्मानं जानाति, आत्मानम् इच्छति इत्यादौ च द्वौ आत्मानौ. अत्र वदति आत्मभेदः प्रकल्प्यते. शरीरात्मा अन्तरात्मा च. So is splitting the atma into two kinds. Shariratma nama sharira rupaha atma. We identify ourselves with the body, even though it might not be true. Annamaya koshaha iti duchyate shariram tasyapi atmatvena vyavaharah asti. यतोहि सर्वत्र अहम् इति यदा वदामः तदा शरीरस्य व्यवहारः बहुत्र दृश्यते. अतः सः शरीरात्मा, अन्तरात्मा, अंतःकरण उपाधिकः पुरुषः नाम जीवात्मा इति द्वौ आत्मानौ. तत्र अंतरात्मा तत् कर्म करोति येन शरीरात्मा सुखदुःखे अनुभवति. सो सुखस्य दुःखस्य च अनुभवः शरीरे एव भवति. शरीरावच्छिन्नः यः आत्मा तत्र अंतरात्मा तत् कर्म करोति. आत्मानम् आत्मना जानाति इत्यत्र व्यापाराश्रयः अंतरात्मा, तत्र तस्य फलाश्रयः शरीरात्मा इति शरीरभेदः कल्प्यते. इत्यादौ च द्वौ आत्मानौ शरीरात्मा अन्तरात्मा च. तत्र अन्तरात्मा तत्कर्म करोति येन शरीरात्मा सुखदुःखे अनुभवति इति कर्मवत्कर्मणा इति सूत्रीय भाष्योक्तरीत्या. भाष्ये अपि इदं निदर्शनं प्रदर्शितम्. अतः भिन्नाधिकरणनिष्ठताम् आदाय. सो अत्र व्यापारस्य अधिकरणम् अन्तरात्मा, फलस्य अधिकरणं शरीरात्मा इति भिन्न अधिकरणनिष्ठताम् आदाय सकर्मकत्वम् इति अवधेयम्. एतादृश विशिष्टप्रयोगेषु आत्मभेदः प्रकल्प्यते. So you are identifying the self as two different things, one as the knower and the other as the know. Jnata jneyah iti bhedah prakalpyate. So even though it is totally the same, tathapi tatra bhedam prakalpya sakarmakatva vyavaharah. Astu avagatam. So we are done with the 15th. Was this the 15th karika? Yes, no, sorry, the 13th karika. Trayodashi, sorry, what was the karika number? Yeah, the 13th karika. Any questions? Yes, Nandakumar, you have to unmute yourself. This last argument which is brought in where... Sorry? No, I cannot. Yeah. Can you hear me? Can you hear me? Yeah, I can hear you, but it's not very clear. Can you please repeat your question? Now, is it clear? Yeah. Tell me. See, my question is, this last argument where this Antaratma and Shariratma was brought in, is it by the Mimamsaka or our author? No, by the Vaiyakaranas themselves. We are justifying that Janati is still Sakarmaka, even though it is, it is the same person. See, we defined Akarmaka as both Phala and Vyapara being in the same Adhikarana, Ekanishtata. In this Atmanam Janati, the Phala and Vyapara are both in the same, right? Ekadhikarana Nishthatvam. So they would argue that then Janati should be Akarmaka in this case. It is not Akarmaka, it is Sakarmaka. So we justify Sakarmakatva by saying, no, it is still Bhinna Adhikarana. There are two Atmas, one of them is the knower, the other is the known. Oh, okay. Okay. Yeah. So that is the answer to the argument. Okay. Thanks. Okay. So, Agre Kridantanam Vishaye Uchyate
So we saw this in brief earlier, the Sadhya Kriya and Siddha Kriya, when we were discussing the first one. So the Sadhya Kriya, Tingantaihi Sadhya Kriya uchyate, Kridantaihi Siddha Kriya iti, tatra bhedaha idanim pratipadyate. So we will see this in the next class. So we will just read the Karikas and then we will not this, sorry. Excuse me, just one moment. फणिभाषित भाष्याब्धेः शब्दकौस्तुभ उद्धृतः तत्र निर्णीत एवार्थः संक्षेपेणेह कथ्यते फलव्यापारयोर्धातुराश्रयेतु तिङस्मृताः फले प्रधानं व्यापारस्तिङर्थस्तु विशेषणं फलव्यापारयोस्तत्र फले तङ्यक्षिणादयः व्यापारे शप्ष्णमाद्यास्तु द्योतयन्त्याश्रयान्वयम् उत्सर्गोऽयं कर्मकर्तृविषयादौ विपर्ययात् तस्माद्यथोचितं ज्ञेयं द्योतकत्वं यथागमं व्यापारो भावना सैवोत्पादना सैव च क्रिया कृण्यो कर्मकतापत्तेर्न हि यत्नोऽर्थ इष्यते किन्तु उत्पादनमेवातः कर्मवत्स्याद्यगाद्यपि कर्मकर्तर्यन्यथा तु न भवेत्तदृशेरिव निर्वर्त्ये च विकार्ये च कर्मवद्भाव इष्यते न तु प्राप्ये कर्मणीति सिद्धान्तोऽत्र व्यवस्थितः तस्मात् करोतिर्धातोः स्याद्व्याख्यानन्नत्वसौतिङाम् पक्ववान् कृतवान् पाकं किं कृतं पक्वमित्यपि किं कार्यं पचनीयं चेत्यादि दृष्टं हि कृत्स्वपि किञ्च क्रियावाचकतां विना धातुत्वमेव न सर्वनामाव्ययादीनां यावादीनां प्रसङ्गतः न हि तत् पाठमात्रेण युक्तमित्याकरे स्फुटं धात्वर्थत्वं क्रियात्वं चेत् धातुत्वं च क्रियार्थता अन्योन्यसंशयस्पष्टस्तस्मादस्तु यथाकरम् अस्त्यादावपि धर्म्यंशे भाव्येस्त्येव हि भावना अन्यत्राशेषभावात्तु सा तथा न प्रकाशते फलव्यापारयोरेकनिष्ठतायामकर्मकः धातुस्तयोर्धर्मिभेदे सकर्मक उदाहृतः आख्यातशब्दे भागाभ्यां साध्यसाधनरूपता प्रकल्पिता यथा शास्त्रे सघन्यादिष्वपि क्रमः साध्यत्वेन क्रिया तत्र धातुरूपनिबन्धना सिद्धभावस्तु यस्तस्याः सघन्यादिनिबन्धनः सम्बोधनान्तं कृत्वोऽर्थाः कारकं प्रथमोऽवतिः धातुसम्बन्धाधिकारनिष्पन्नमसमस्तनन्य तथा यस्य च भावेन षष्ठी चेत्युरितं द्वयं साधुत्वमष्टकस्यास्य क्रिययैवावधार्यताम् यदि पक्षेऽपि वत्यर्थः कारकञ्चनन्यादिषु अन्वेति त्यज्यतां तर्हि चतुर्थ्या स्पृहि कल्पना अविग्रहागतादिस्था यथा ग्रामादिकर्मभिः क्रिया सम्बध्यते तद्वत् कृतपूर्व्यादिषु स्थिता कृत्वोऽर्थाः क्त्वातुमुन्वत्स्युः इति चेत् सन्ति हि क्वचित् अतिप्रसङ्गो नोद्भाव्योऽभिधानस्य समाश्रयात् भेद्यभेदकसम्बन्धोपाधिभेदनिबन्धनं साधुत्वं तदभावेऽपि बोधो नेह निवार्यते श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते. धन्यवादाः. So next class we will have on Thursday afternoon, same time.